ॐ कुबेराय नमः ॐ धनदाय नमः ॐ श्रीमते नमः ॐ यक्षेशाय नमः ॐ गुह्यकेश्वराय नमः ॐ निधीशाय नमः ॐ शङ्करसखाय नमः ॐ महालक्ष्मीनिवासभुवे नमः ॐ महापद्मनिधीशाय नमः ॐ पूर्णाय नमः ॐ पद्मनिधीश्वराय नमः ॐ शङ्खाख्यनिधिनाथाय नमः ॐ मकराख्यनिधिप्रियाय नमः ॐ सुकच्छपाख्यनिधीशाय नमः ॐ मुकुन्दनिधिनायकाय नमः ॐ कुन्दाख्यनिधिनाथाय नमः ॐ नीलनिध्यतिपाय नमः ॐ महते नमः ॐ वरनिधिदीपाय नमः ॐ पूज्याय नमः ॐ लक्ष्मीसाम्राज्यदायकाय नमः ॐ इलपिलापत्याय नमः ॐ कोशाधीशाय नमः ओम् कुलोचिताय नमः ओम् अश्वारूढाय नमः ओम् विश्ववन्द्याय नमः ॐ विशेषज्ञाय नमः ॐ विशारदाय नमः ॐ नलकूबरनाथाय नमः ॐ मणिग्रीवपित्रे नमः ओम् गूढमन्द्राय नमः ॐ वैश्रवणाय नमः ॐ चित्रलेखामनःप्रियाय नमः ओमेकपिनाकाय नमः ओम् अलकाधीशाय नमः ॐ पौलस्त्याय नमः ॐ नरवाहनाय नमः ॐ कैलासशैलनिलयाय नमः ॐ राज्यदाय नमः ॐ रावणाग्रजाय नमः ॐ चित्रचैत्ररथाय नमः ॐ उद्यानविहाराय नमः ॐ विहारसुकुतूहलाय नमः ॐ महोत्साहाय नमः ॐ महाप्राज्ञाय नमः ॐ सदापुष्पकवाहनाय नमः ॐ सार्वभौमाय नमः ॐ अङ्गनाथाय नमः ॐ सोमाय नमः ॐ सौम्यादिकेश्वराय नमः ॐ पुण्यात्मने नमः ॐ पुरुहूतश्रिय नमः ॐ सर्वपुण्यजनेश्वराय नमः ॐ नित्यकीर्तये नमः ॐ निधिवेत्रे नमः ॐ लङ्काप्राक्तननायकाय नमः ॐ यक्षिणीवृताय नमः ॐ यक्षाय नमः ॐ परमशान्तात्मने नमः ॐ यक्षराजे नमः ॐ हृदयाय नमः ॐ किन्नरेश्वराय नमः ॐ किम्पुरुषनाथाय नमः ॐ खड्गायुधाय नमः ॐ वशिने नमः ॐशानदक्षपार्श्वस्थाय नमः ॐ वायुवामसमाश्रयाय नमः ॐ धर्ममार्गनिरताय नमः ॐ धर्मसम्मुखसंस्थिताय नमः ॐ नित्येश्वराय नमः ॐ धनाध्यक्षाय नमः ॐ अष्टलक्ष्म्याश्रितालयाय नमः ॐ मनुष्यधर्मिणे नमः ॐ सुकृतिने नमः ॐ कोशलक्ष्मीसमाश्रिताय नमः ॐ धनलक्ष्मीनित्यवासाय नमः ॐ धान्यलक्ष्मीनिवासभुवे नमः ॐ अष्टलक्ष्मीसदावासाय नमः ॐ गजलक्ष्मीस्थिरालयाय नमः ॐ राज्यलक्ष्मीजन्मगेहाय नमः ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः ओमखण्डैश्वर्यसंयुक्ताय नमः ॐ नित्यानन्दाय नमः ओम् सुखाश्रयाय नमः ॐ नित्यतृप्ताय नमः ॐ निराशाय नमः ओम् निरुपद्रवाय नमः ॐ नित्यकामाय नमः ॐ निराकाङ्क्षाय नमः ॐ निरुपाधिकवासभुवे नमः ॐ शान्ताय नमः ॐ सर्वगुणोपेताय नमः ॐ सर्वज्ञाय नमः ॐ सर्वसम्मताय नमः ॐ सदानन्दकृपालयाय नमः ॐ गन्धर्वकुलसंसेव्याय नमः ॐ सौगन्धिककुसुमप्रियाय नमः ॐ स्वर्णनगरीवासाय नमः ॐ निधिपीठसमाश्रयाय नमः ॐ महामेरूत्तरस्थाय नमः ॐ महर्षिगणसंस्तुताय नमः ॐ तुष्टाय नमः ॐ शूर्पणघाज्येष्ठाय नमः ॐ शिवपूजारताय नमः ओम् अनघाय नमः ॐ राजयोगसमायुक्ताय नमः ॐ राजशेखरपूज्याय नमः ॐ राजराजाय नमः